स्वसमेतुते विश्वतः सोमवृष्णियं भवावाजस्य दङ्घते ॐ आप्यायस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य दङ्घते क्षीरेण स्नपयामि शीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो ऋत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्यैशानः अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वद वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मश्शरद्दविः सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाजभवे भवस्त्वमान् भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो कलविकरणाय नमो कलाय नमो कलप्रमदनाय नमः सर्वभूतदमनाय नमो